उमासहस्रम् एकत्रिंशस्तबकं 31 चाप्टर्। धरस्मितश्रीकपटासु पर्वा श्रोतस्विनी पर्वतजास्य जाता पङ्कं मम क्षालयतादशेषं संसारमग्ने हृदये विलग्नम् हाराट्टहासेन समं मिलित्वा पित्रेव पुत्रो गुरुणेव शिष्यः विभ्राजमानो मम शङ्करोतु हासाङ्कुर केसरिवाहनायाः नमः शिवायै भनतद्विपादो युष्माकमग्र्यां दिषणां ददत्यै आधारचक्रेशितुरम्बिकायै ब्रह्माण्डचक्रस्य विधायिकायै नदन्ति गावोऽपि विशिष्टकाले श्वम्बेति यो नाह्वयते स किं न लक्ष्यं पुनः प्राणवदस्तु सर्वं सर्वस्य चान्तर्हि परास्ति शक्तिः आत्मन्युतान्यत्र विधाय लक्ष्यं तां शक्तिमाद्यामखिलेषु सुप्तां यावत् प्रबोधं मुहुराह्वयस्व प्रबुध्यते सा यदि किं नु असाध्यम् एनाम शान्तिं परमां वहन्तो नामानि सीताचलपुत्रिकायाः संकीर्तयन्तो विजने वसन्ति जयन्ता तादपि ते जयन्ति नामानि संकीर्तयतां जनानां कारुण्यवत्या करिवक्त्रमातुः पुनर्जनन्या जठरे निवासा दायासवत्ता भवतीति मिथ्या पापैः समन्तात् समभिद्रुतोऽपि विश्वस्य ते विक्रममस्मि धीरः न चेद्रसङ्घे भवति ब्रवीति नामानि सीतां सुब्रुतो हतोऽहम् देहीति सम्पल्लवदर्पितानां द्वारेषु घोषं कुरुषे परेषां भवानि भद्रे भुवनाम्बदुर्गे पाहीति नायाति किमम्ब जिह्वे वाक्यानि वक्तुं यदि ते रसग्ने रसोज्ज्वलानि व्यसनं गरीयः किं वा नमोन्तानि सुधां किरन्ति नामानि नो सन्ति कुमारमातुः यद्गीयते शैलसुताभिधानं तदेव बोध्यं सुकृतं प्रधानम् अज्ञानि लोकस्य कृते भणन्ति यज्ञादिपुण्यानि पराणि विघ्नाः साम्ना प्रयुक्तेन जगद्वशे स्यात् नाम्ना सदोक्तेन जगद्विन्नेत्री वेदो भयं सम्यगिदं कृतीयो भवे भयं तस्य कुतोऽपि न स्यात् संकीर्तनात् तुष्यति सर्वयोषा तुष्टा त्वभीष्टं न ददाति नैषा इमं त्वभिज्ञाय जगत्युपायं व्रजन्त्यपायं बहुधा मनुष्याः भाषे भुजङ्गाभरणप्रियाय नामानि कामानि तरान् विहाय अपि प्रपञ्चातिघोरकृत्यं करोतु किं मां तरणेरपत्यम् यज्ञेन दाने कठिनव्रतैर्वा सिद्धिं य इच्छेत् स गृहीत्मिच्छेत् मातुः शयानोऽङ्कतले शशाङ्कं
महेश्वरीं कीर्तयतस्तु सिद्धिः रहस्यतन्त्राणि विविच्य दूरं व्याजं विमुच्य प्रवदामि सारं नामैव कामारि पुरन्द्रिकायाः सिद्धेर्निदानं न मखोनदानम् पीयूषमीषन्मधुरं भणन्ति ये नाम रामाधरपानलोलाः कामारि रामाह्वयगानलोलाः कवीश्वराः काञ्जिकमालपन्ति सुधाघटकोऽप्यधरो वधूनां कविसुधातोयधरोऽभिधेयः अयं सुधावीचिवितानमाली नाम प्रणादो नगकन्यकायाः सुरालये भाति तरां सुधैका सुधा परावाचि महाकवीनां बिम्बाधरे कञ्जदृशां सुधान्या सुधेतरा नामानि लोकमातुः माधुर्यमाभात्यधरे वधूनां चकोरबन्धो शकले प्रसादः त्रिस्रोतसो वारिणि पावनत्वं त्रयं च नाम्नि त्रिपुराम्बिकायाः या माधुरी प्रेमभरेण दष्टे जागर्ति कान्तावरदन्तचेले सा दृश्यते भक्तिभरेण गीते धराधराधीशसुताभिधाने यत्ते जगल्लम्पटकेऽपि वर्णास्तन्मे मृतं नाम नगात्मजायाः लालामयो यो मम तं ब्रवीषि सुधामयं श्रीदशनच्छदं त्वम् उच्चारयोच्चाटितपातकानि नामानि जिह्वे भुवनस्य मातुः तदा वदामो मधुचूतरम्भा रामाधरास्ते रुचये यदि स्युः आक्षेपमिक्षोरधिकं विधत्ते पीयूषदोषानभितोऽभिधत्ते कान्ताधरारब्धुदुरन्तवादः कपर्दिकान्तावरनामनादः विश्वासहीनैः सुतरामबोध्यं नामानुभावं नगकन्यकायाः जयन्तु सिद्धैरपि गीयमानं गायन्त्य एता उपजातयो नः। श्री उमये नमः। श्री उमये नमः। श्री उमये नमः।